श्री दुर्गायै नमः अधतृतीयोध्यायः मध्यमचरित्रम सेनाधिपतुलतो पाटुगा महिषासुरनि वधिंचटा ध्यानं ॐ उज्ज्य भानु सहस्रकांति मरुणक्षौमान शिरोमालिकाम् रक्तालिप्तमयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जयदधतिं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं स्थिताहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिकां स देवीं सरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तो तस्य तो तस्यच्छित्त्वा ततो देवी लीलयैव सरोत्करान् जघानतुरगान् वाणैर्यन्तारं चैव वाजिनां वा चिच्छेद च धनुःसद्यो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः धन्वा विरथो हतास्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि अजघ अजगा, आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभीरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुं चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मोपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकादृतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षे पचामरः शूलं बाणैस्तदपि साक्षिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति तेति संरब्धौ प्रहारैरतिदारुणैः ततो खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामासचोद्धतम् बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि न कायात् दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामासतान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथापरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमरेण भ्रमणेन च निश्वासपवने नान्यान् भूतले। निपात्य प्रमधानीकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुचांश्चिक्षे पचननाद च वेगभ्रमणविक्षुण्णामही तस्य व्यसीर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः धृतश्रृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासा निलास्ताश्चतसो निपेतुर्नभसोऽचलाः इति क्रोधसमाध्मातमापतम् दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा तस्य वैपाशं तं बबन्धमहासुरं तत्याजमाहिशं रूपं सोऽपि बद्धो महामृधे ततः सिंहो यावत् तस्याम्बिकाशिरः चिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एव देवी चिच्छेदसायकै तं खड्गचर्मणा सार्धं ततः सोभून्महागजः करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गे न निरकृन्तत ततो महासुरो भूयो माहिशं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना नर्दचासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितां स्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरं देव्युवाच गर्जगर्जक्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयिहतेऽत्रैव देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीद् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततोहाकृतं सर्वं दैत्यसैन्यं न नाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुगुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरोगणाः तुदेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन ऋतुश्चाप्सरोगणाः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः ॐ तत्सदु महिषासुरमर्दनी मातपू जयमु जयमु हरिः वो